श्रीमते रामानुजाय नमः। श्रीमते निगमान्तमहादेशिकाय नमः। श्रीमहालक्ष्मी प्रपत्तिः भवाम्बोधो मज्जतां मादृशानां प्रणम्राणां रक्षणे सानुकम्पां स्वभर्तारं सस्मितं चोदयन्तीं महालक्ष्मीं त्वां शरणं प्रपद्ये। समां न्यायैर्गीयमानानुभावां गुणैः सर्वैर्भासमानां शुभाङ्गीं कृपावृष्टिं तन्वीतिमाश्रितौगे महालक्ष्मीं त्वां शरण्यं प्रपद्ये। मुनीनां ह्यत्पङ्कजे राजहंसीं सुरैर्नित्यं पूज्यमानाङ्कि पद्मां हरैर्वक्षस्यात्तवासां प्रहृष्टां महालक्ष्मीं त्वां शरणं प्रपद्ये। स्वसंस्मृत्या शोषिताशेष पापां सदा श्लेषात् तोषितान् मेषचित्तां नमद्वर्गे वात्सलीं सन्दुहानां महालक्ष्मीं त्वां शरण्यां प्रपद्ये। पुरा देवैर्मथ्यमाने सुदात्तं पयःपुरे दुग्धसिन्धोरुदीतां दिशः सर्वा भासयन्तीं स्वदीप्त्या महालक्ष्मीं त्वां शरण्यां प्रपद्ये। सुरव्राते प्रेक्षमाणे समस्ते विशन्तीं है विष्णुवक्षो विशालं हरेर्वक्त्रं सस्पृहं वीक्षमाणां महालक्ष्मीं त्वां शरण्यां प्रपद्ये। स्वया भासा सर्वतो भासयन्तीं इहोङ्कारक्षेत्र आविर्विभूतां दयापूरे विश्वमाप्याययन्तीं महालक्ष्मीं त्वां शरणं प्रपद्ये। सतस्रातुं प्राप्तनानावतारे निजे पत्यो स्वीकृतानेकरूपां सखी भावदैकमत्यं ददानां महालक्ष्मीं त्वां शरण्यां प्रपद्ये। विहारार्थं कोमले शेषभोगे सतां चित्ते निर्मले वेदमौलौ समं पत्या मातरं तां शयानां महालक्ष्मीं त्वां शरण्यां प्रपद्ये। इमं वाणी स्थाविका तद्विभूते भवानीयं चामरग्राहिणीति वचो भङ्गी शृण्वतीं किङ्करीणां महालक्ष्मीं त्वां शरण्यां प्रपद्ये। लक्ष्मी प्रपत्तिमेतां कविना सरलेन राघवेणोक्तां यः पठति तस्य कामाः लक्ष्म्याः कृपया तदैव सिद्ध्यन्ति इति श्रीमहालक्ष्मी प्रपत्तिः समाप्ता।